कृष्णदे मुखाभ्यामुदते नमो बाहुभ्यान्तवधन्वने परिते धन्वनो हेतिरस्मां वृणक्तु विश्वतः अभोज इषुधिस्तवारे अस्मन्निधेहितम् ॐ शान्तिः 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 ॐ रात्रिर्यक्षदागती पूरुद्रा देव्याक्षभिः विश्वा अधिश्रियोधिता पूर्वप्रा अमर्त्या निमतो देव्योद्वताः ज्योतिषा बाधते तमाः निरुस्पसारमस्कृदोषसं देव्या आजति अवेदोहासते तमाः सानो अद्यजस्या वजन्नितेजामन्न विक्ष्महि वृक्षेण वासतिं वजाः निग्रामासो अविक्षदनिबद्धन्दो निवक्षिणाः निश्चेनासश्चिदद्भिलाः यावजा मृत्यावृकं जपजस्ते नमोऽन्ये अधानः सुतरा भव उपामा देवी शब्दमः कृष्णं यज्ञमस्थिता उषारणे वाजादजा उपादेगा इवाकारं वृणेष्वदोहितत्तिवः रात्रिस्तो पद्मजिज्ञुषे ॐ शान्तिः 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 ॐ श्रीदेव्युवाच साधु साधु महादेव कभयस्व महेश्वर येन सम्पद्विधानेन साधकानाञ्जयप्रदम् विना जपं विना होमं विना मन्त्रं विना हनुतिं यस्य स्मरणमात्रेण साधको धरणीपतिः श्रीभैरव उवाच शृणु देवि प्रवक्ष्यामि